नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरळराज्य विद्यालय शास्त्रोत्सवस्य औपचारिकम् उद्घाटनकर्म विद्याभ्यासमन्त्री श्री शिवन्कुट्टी निर्वहत्। 14 जिल्लायाः अयुताः शास्त्रप्रतिभाः मत्सरस्य भागभाजः भवन्ति। शास्त्रीय गणित प्रवृत्तिपरिचय सामूहिक शास्त्र सूचना प्रौद्योगिक प्रवृत्त्युन्मुख मेखलानामेव मत्सराः आगच्छन्ति। सम्पूर्ण शास्त्रोत्सवः 6 वेदिकासु आरभन्ते। विद्याभ्यास मन्त्रिणा साकं मन्त्री एम.बी. राजेश, पालक्काड एम.एल.ए. राहुल माङ्कुट्टं च सन्निहिताः अभवन्। विवादपुरुषस्य राहुल माङ्कुट्टतिल महोदयस्य सान्निध्ये अतृप्ता नगरसभा अध्यक्षा श्रीमती मिनी कृष्णकुमार वेदिकातः निरगात् च। वनिता क्रिकेट क्रीडायाः सोज्ज्वल समापनात् परं नूतन पद्धत्यः प्रख्याप्य इंडियन क्रिकेट क्लब आगामिनि 19विंशत्यधिक-द्विसहस्रतम वर्षे मत्सरार्थिनां संख्याः 8तः 10 संख्यां यावत् वर्धापयितुं निश्चिताय च। अस्मिन् वर्षे अन्तिमक्रीडायां दक्षिणाफ्रिका संघान् अभिभूय एव भारत क्रिकेट संघः विजयपथम् आरुरोह। प्रेक्षकाणां संख्यायां च बृहती वर्धना अस्मिन् वर्षे अजायत च। अन्तिमक्रीडां द्रष्टुं 18.5 कोटि प्रेक्षकाः जियो हॉटस्टार प्रक्षेपणं विनियुक्तवन्तः। सर्वास्वपि स्पर्धासु आहत्य 44.6 कोटि प्रेक्षकाः आसन्। धन्यवादः।